रावण बिहारी लाल की जय। ओम श्री परमात्मने नमः। विष्णु सहस्रनाम स्तोत्रम यस्य स्वर्णमात्रेण जन्म संसार बंधनात् विमुच्यते नमः तस्मै विष्णुवे प्रविष्णवे नमः समस्त भूतानां मादिभूताय भूभृते अनेक रूप रूपाय विष्णुवे प्रविष्णवे। वैशंपायनुवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनों पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वापि एकं परायणम् अस्तुवन्ताकं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मा सर्वधर्माणां भवतः परमो मतः किं जपन्मुचिते जन्तुर्जन्म संसार बन्धनात्। भीष्मवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षमस्तुवन्नित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षम् अस्तु वर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मंगलानां च मंगलम् दैवतं देवतानां च भूतानां योऽव्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे सुडु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभु भूतकृत भूत भृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपु श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिनिद्रव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनामो अमरप्रभु विश्वकर्मा मनुत्वष्टा अस्थविष्ठा अस्थविरो ध्रुवः आग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपरि मेयात्मा सर्वयोग विनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः श्वसुतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेद विद्यंगो वेदांगो वेदवित् कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दृष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघा शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर् महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशि वपु श्रीमान् मे आत्मा महादृदक महेश्वासो मही भर्ता श्रीनिवासा सतां गतिः अनिरुद्धासुरानंदो गोविंदो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः संधाता संधिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः
गुरुर्गुरुतमो धाम सत्यासत्य पराक्रमः निमिषो अनिमिषः श्रग्वी वाचस्पतिरुदारधेः अग्रणिर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रवर्धनः अह संवर्तको वह्निर्निलोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कृता सत्कृतः साधुर्जङ्घुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशिष्टकृत् शुचिः सिद्धार्था सिद्ध संकल्पः सिद्धितः सिद्ध साधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च युक्तः श्रुतिसागरः सुबुधो दुर्धरो वाङ्गी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्धुतिधरः प्रकाशात्मा प्रतापनः रिद्धा स्पष्टक्षरो मन्त्रश्चन्द्रार्षुर्भास्करद्युतिः अमृतासूद्भवो भानुः शशबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभुवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित नन्तजित इष्टो विशिष्टः शिष्टेटः शिखण्डी नवसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रत्यः प्राणः प्राणदो वासवानुजः अपां निधिर्धिष्ठानं प्रमत्तः प्रतिष्ठितः अस्कन्धः अस्कन्धरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु रादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अन्नकूलः सतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः सम्यग्गो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवाक्षो बडो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परद्धि परमस्पष्ट तुष्ट पुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतु सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः अस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्टा अस्तविष्टोर्भूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्रे क्षमः क्षामः समीहनः यज्ञिज्जो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मा सुघोषा सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मकृत् धर्मे सदसत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभिस्तनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूर्दक्षिणः सोमपो मृतपः सोमः पुरजितपुरुषोत्तमः विनयोदयः सत्यसन्धो दासार्हः सत्त्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिर्नन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्यः कृतिज्ञो मेदिनीपतिः त्रिदशाध्यक्षो महासङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तचक्रगदाधरः वेधाश्वाङ्गोजिता कृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर् दारुणो द्रविणप्रदः दिव्य अस्पृक् सर्वद्रव्यासो वाचस्पतिर्यो निजः त्रिसामा सामगः साम
निर्वाणं भेषजं भिषक् संन्यासाकृच्छमः शान्तो निष्ठा शान्ति परायणं शुभांगा शान्तितः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्स वक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीसा श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेया श्रीमालोकत्रयाश्रयः स्वच्छा शृंगा शतानंदो नंदज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्छिन्न संशयः उदीर्ण सर्वतश्चक्षुर्निशा शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो अमित विक्रमः कालिनेमिनिः वीरः शौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशिव पूर्वविष्णुर्वीरो अनंतो धनंजयः ब्रह्मणो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः अस्तभ्यः अस्तवप्रियः अस्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरिता पुण्यः पूर्णकीर्तिर्नामयः मनोजस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवा सर्वासु नलयो नलः दर्पः दर्पदो द्रप्तो दुर्धरोऽथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनेकः सवः कः किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांग चंदनांगदी वीरः विषमाशून्यो घृता शीरचलश्चलाः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो वृषो द्युतिधरः सर्वशस्त्र भृतांवरः प्रग्रहो निग्रहो व्यग्रो नैक श्रृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गते चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्नाभा सुलोचनः अर्को वायुसनः संगी जयंता सर्वविद्ये सुवर्णबिंदुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुंदरः कुंदः पर्जन्यः पावनो नीलः अमृता सोमृतवपुः सर्वज्ञा सर्वतोमुखः सुलभा सुव्रतः सिद्धा शत्रुजिच्छत्रुतापनः निग्रोधो दुम्बरो अस्वस्थः चारुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तिर्नघो अचिन्त्यो भयकृत् भयनाशनः अडुर्बृहत्कसः अस्थूलो गुणभ्रन्निर्गुणो महान् अधृतः स्वधृतः स्वांशः प्राङ्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशा सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमेता दमः अपराजितः सर्वसो नियंता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राया प्रियार्होर्हा प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर उत्भुक् विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुक् भोक्ता सुखदो नैक जोग्रजः अनिर्विष्टाः सदामर्षि लोकधिष्ठान् मद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तितः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः औरौद्रः कुण्डली चक्रिर्
विक्रमिर्जित शासनः शब्दादिगः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्युत्तमो वीतभयः पूर्ण श्रवण कीर्तिनः उत्तारणो दुष्कृतिः पूर्णो दुःस्वप्ननाशनः वीरः रक्षणः संतो जीवन पर्यवस्थितः अनंत रूपो अनंत सृजित जित मन्युर्भयापहः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जन जन्मादिर भीमो भीम पराक्रमः आधार निलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगा सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञ यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत यज्ञ गुह्य मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदनः तृष्टा चितीसः पापनाशनः शंख भ्रन्नंदकी चक्री सार्ग धन्वा गदाधरः रथांगपाणि रक्षोभ्या सर्वप्रहरण युधः ओम सर्वप्रहरण युध ओम नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां शास्त्रं दिव्या नामशेषेण प्रकीर्तितं या इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किंचित् सोऽहमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सदोत्थाय शुचित् तद्गत मानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेया प्राप्नोति यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दते भवति रोगो द्युतिमान् बलरूप गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तो मुच्येत तापन्न आपदः दुर्गाण्यति तरत्यासो पुरुषः पुरुषोत्तमम् अस्तुवन्नां सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मृत्योर्वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमम् अस्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्म सुख शान्ते श्री धृति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे द्यौः स चन्द्रार्क नक्षत्रा खं दिशो भोर्महोदधिः वासुदेवस्य वीरेण विधृतानि महात्मनः ससुरासुर गंधर्वं स छोरगरासमं जगद्वसेद वर्तेदं कृष्णस्य सचराचरम् इंद्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मन्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनामाचारः प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाः शस्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकान् व्यापी भूतात्मा भुक्ते विश्वभुग्व्ययः इमम् अस्तवनं भगवतो विष्णोर्व्यासेन कीर्तितं पठेत् य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं नाते यान्ति पराभवम् ओम तत्सदिति श्री महाभारते शतसहस्त्रयां संहितायां वैयासिक्या
मानुशासनिके पर्वणे भीष्म युधिष्ठिर संवादे श्री विष्णु दिव्य सहस्त्रनाम स्तोत्रम संपूर्णम। बोल वृंदावन बिहारी लाल की जय।